अंभो बिंदुग्रहण चतुरान् चातकान् वीक्षमाणाः श्रेणीभूताः परिगणनया निर्दिशन्तो बलाकाः त्वामासाद्य स्तनितसमये मानयिष्यन्ति सिद्धाः सोत्कम्पानि प्रिय सहचरी संभ्रमालिङ्गितानि मानयिष्यन्ति इत्यत्र क्रियापदम् मानयिष्यन्ति सम्माननं कुर्वन्ति माननीयः त्वम् इति चिन्तयन्ति माननीयः त्वम् हे मेघ त्वं माननीयः मान्यवरः त्वम् इति सिद्धाः मानयिष्यन्ति सिद्धाः सेलिब्रेट् कुर्वन्ति इत्यर्थः त्वां सेलिब्रेट् कुर्वन्ति तव प्रशस्तिं कुर्वन्ति सिद्धाः सिद्धाः किमर्थं तव प्रशस्तिं कुर्वन्ति तव श्लाघां कुर्वन्ति किमर्थं मानयिष्यन्ति सिद्धाः अन्तरिक्षे वसन्ति तत्र किं भवति अन्तरिक्षे वर्षारम्भे अंभोबिंदुग्रहण चतुरान् चातकान् वीक्षमाणाः चातकपक्षिणः किं कुर्वन्ति चातकपक्षिणः मेघात् पतन्तम् अंबोबिन्दुं गृह्णन्ति भूमौ पतितसलिलं पीत्वा तु रुग्णाः भवन्ति रोगपीडिताः भवन्ति तेषां स्वास्थ्य भङ्गं भवति इति कृत्वा साक्षात् वृष्टिकणमेव पिबन्ति वृष्टिकणग्रहणे निपुणाः भवन्ति चतुराः नाम निपुणाः तेषां चातुर्यमस्ति इत्यर्थः चातकाः कीदृशाः चातकाः अंभोबिन्दु जलबिन्दु ग्रहण चतुराः तान् अंभोबिन्दु ग्रहण चतुरान् चातकान् चातकपक्षिणः वृष्टिबिंदु ग्रहणार्थम अंतरिक्षे उत्पतन्ति अंतरिक्षे एव सिद्धाः अपि वसन्ति सिद्धाः सिद्धैः वीक्षमाणाः भवन्ति सिद्धैः एते चातकपक्षिणः वीक्षमाणाः दृश्यमानाः सन्दृश्यमानाः सन्ति इत्यर्थः सन्दृश्यमानाः वीक्ष्यमाणाः सन्ति वीक्षमाणाः सिद्धाः कान् चातकान् वीक्षमाणाः चातकान् इति कर्म पदं द्वितीय बहुवचनान्तं सिद्धा इति प्रथमा बहुवचनान्तं सिद्धाः वीक्षमाणाः कान् वीक्षमाणाः चातकान् वीक्षमाणाः कीदृशान् चातकान् अंभोबिन्दुग्रहण चतुरान् चातकान् वीक्षमाणाः सिद्धाः तत्काल एव समान समये एव बलाकाः निर्दिशन्तः अपि सिद्धाः भवन्ति बलाकाः क्रेन्स् बलाकाः अपि प्रावृडारम्भे वर्षाकालारम्भे उड्डीय श्रेणीभूताः उड्डीय उड्डयन्ते इति वयं पूर्वमेव श्लोके दृष्टवन्तः श्रेणीबद्धाः इति तोरणसृजम् आविष्कुर्वन्ति श्रेणीबद्धाः बलाकाः तोरणसृजम् आविष्कुर्वन्ति आकाशे गगने तो मार्गे तव स्वागतार्थम् इति पूर्वमेव श्लोके दृष्टवन्तः बलाकाः तादृशबलाकाः श्रेणीभूताः बलाकाः अत्र द्वितीयबहुवचनान्तं श्रेणीभूताः द्वितीयबहुवचनान्तं बलाकाः द्वितीयबहुवचनान्तं सिद्धाः बलाकाः निर्दिशन्तः एवं अंगुलिं पुरतः न्यस्य पुरतः निधाय परिगणनया तत्र सिद्धाङ्गनाः सन्ति किल सिद्धाः सन्ति सिद्धाङ्गनाः अपि सन्ति सिद्धाङ्गनाः सिद्धाः स्वपत्नीं दृष्ट्वा निर्दिशति एका बलाका द्वे बलाके तिस्रः बलाकाः चतस्रः बलाकाः पञ्चबलाकाः इति एकं द्वे त्रीणि चत्वारि इति प्रथमबलाकः द्वितीयबलाकः तृतीयबलाकः चतुर्थबलाकः पञ्चमबलाकः तत्र पश्य षष्ठबलाकः तत्र पश्य सप्तमबलाकः बलाकः इति परिगणनया निर्दिशन्तः बलाकाः अत्र अद्य तु 20 बलाकाः आगताः श्रेणीबद्धाः पश्य एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त इति परिगणनया बलाकाः श्रेणीभूताः परिगणनया निर्दिशन्तः सिद्धाः त्वां मानयिष्यन्ति
किमर्थं त्वां मानयिष्यन्ति स्तलितसमये त्वमपि तूष्णीं न तिष्ठति खलु तत्र वर्षारम्भे गगने आविर्भूत्वा गगने प्रकटीभूत्वा तत्र गर्जनं करोति मेघः किं करोति गर्जनं करोति स्तनितं करोति स्तनितं नाम गर्जनं मेघगर्जनं मेघशब्दः इत्यर्थः स्तनितसमये भीत्या सिद्धाङ्गनाः किं कुर्वन्ति सिद्धाङ्गनाः सिद्धान् प्राप्य दृढम् आलिङ्गनं कुर्वन्ति भीत्या तडिद्भीत्या सिद्धाङ्गनाः सिद्धान् दृढम् आलिङ्गनं कुर्वन्ति इति कृत्वा सोत्कम्पानि प्रिय सहचरी संभ्रम आलिङ्गितानि आसाद्य प्राप्य प्रिय सहचरीणां संभ्रमात् कृत आलिङ्गितानि संभ्रमानि आलिङ्गितानि सोत्कम्पानि उत्कम्पसहितानि उद्वेगसहितानि उत्कम्पसहितानि उद्वेग they are excited agitated because of fear प्रियसहचरी संभ्रम आलिङ्गितानि सोत्कम्पानि आसाद्य स्तनितसमये आसाद्य सिद्धाः त्वां मानयिष्यन्ति अरे त्वम् आगतः गर्जनं कृतवान् त्वम् इति कृत्वा मम भार्या मां दृढम् आलिङ्गितवती इति स्वयं यदा स्यालङ्कनं प्राप्नोति कश्चित् पुरुषः तस्य अधिकपुलकः भवति अधिक आनन्दः भवति इति कृत्वा अत्र मानयिष्यन्ति अरे मेघकारणेन अस्माकम् आलिङ्गितानि प्राप्तानि इति अम्भोबिन्दुग्रहणचतुरांश्चातकान् वीक्षमाणाः श्रेणीभूताः परिगणनया निर्दिशन्तो बलाकाः स्वामासाद्य स्तनितसमये मानयिष्यन्ति सिद्धाः सोत्कम्पानि प्रियसहचरी सम्भ्रमालिङ्गितानि तात्पर्यार्थ स्पष्टः अभूत् इति मन्ये अम्भोबिन्दूनां वर्षोदबिन्दूनाम् उदबिन्दूनाम् उदकबिन्दूनाम् उदकस्य उद इति आदेशः वर्षोद तदेव उदधिः इति वदामः वर्षोदबिन्दूनां ग्रहणे सर्वं सः पतितमम्बुनचातकस्य हितम् इति शास्त्रात् भूस्पृष्टोदकस्य तेषां रोगहेतुत्वात् अंतराले एव स्वीकारे चतुरान् चातकान् वीक्षमाणाः कौतुकात् पश्यन्तः श्रेणीभूताः बद्धपङ्क्तिः अभूततद्भावेष्विः इति सूत्रं श्रेणीभूताः पूर्वम् अविद्यमाना श्रेणी इदानीं सञ्जातश्रेणी इति श्रेणीभूताः इति अभूततद्भावेष्विः शुद्धीकृतं पूर्वम् अशुद्धम् इदानीं शुद्धं कृतं शुद्धीकृतम् इति वत् अभूततद्भावेष्विः बलाकाः बकपङ्क्तिः परिगणनया एकाद्वैतस्वे इति संख्यानेन निर्दिशन्तः हस्तेन दर्शयन्तः सिद्धाः स्तनितसमये त्वद्गर्जितकाले सोत्कम्पानि उत्कम्पपूर्वकानि प्रियसहचरीणां संभ्रमेण आलिङ्गितानि आसाद्य प्राप्य स्वयं ग्रहण आश्लेष सुखम अनुभूय इत्यर्थः आश्लेषो नाम आलिङ्गनं नमः शिवाभ्यां नव यौवनाभ्यां परस्पराश्लिष्ट वपुर्धराभ्याम् इति शङ्करपार्वतीभ्यां श्लोक स्रग् अस्ति तत्र परस्पर आश्लिष्ट वपुर्धराभ्याम् आश्लेषो नाम आलिङ्गनं परिष्वजः इत्यर्थः स्वयं ग्रहण आश्लेष सुखम अनुभूय इत्यर्थः त्वां मानयिष्यन्ति त्वन्निमित्तात् सुखलाभस्य इति भावः पठित्वा विरमामः अम्भोबिन्दुग्रहणचतुरान् चातकान् वीक्षमाणाः श्रेणीभूताः परिगणनया निर्दिशन्तो बलाकाः वामासाद्य स्तनितसमये मानयिष्यन्ति सिद्धाः सोत्कम्पानि प्रियसहचरी सम्भ्रमालिङ्गितानि
Iti prakshipta sloka. Prakshiktava nama interpolated. This is considered an interpolation by scholars. They don't think this is part of the original Meghaduta. It is considered to be a. But since the sloka is good, generally almost all commentators have made a comment. They have given their comments on the sloka. There are a few slokas which are considered interpolation, which are just stated. Their no commentary is given. But in this case, commentary is given. Okay, that is Tatra Sagayana.